दशकं 31 बलिदर्प उच्छेदः। प्रीत्या दैत्यः तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचितरचयन् अञ्जलिं सञ्जगाद। मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्यै। तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमनाः दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासित त्वं सर्वं देहि इति तु निगदिते कस्य हास्यं न वा स्यात्। विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनेत्यालपत्वां सदृप्यन् यस्मादर्पात् त्रिपदपरिपुत्यक्षमः क्षेपवादान् बन्धं चासो अगमत अतदर्होऽपि गाढोपशान्त्यै पादत्रया यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातुकामे ततोऽयम् दैत्याचार्यः तव खलु परीक्षार्थिनः प्रेरणार्थं मा देयं हरिरयमिति व्यक्तमेवाबभाषे। याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं सकलमपि स प्रापयत् तोयपूर्वम् निस्सन्देहं दितिकुलपतो त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुऋषयः सामरा पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैः आवृदतवदीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैः असिजत् अपुनात् यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते केचरैरुत्सवेऽस्मिन् बेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली तावद्दैत्याः त्वनुमतिमृते बत्तुरारब्धयुद्धाः देवोपेतैः भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैः इति बलिगिरा तेतपातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीयिकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मोद्ने प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वाम् दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिवविजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्तानितमकवरः पाहि वातालयेश गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण किल गुरु भगवन् नमस्ते. Friends, we did not start when we started recording, no, we did not start with any planning, but it has so happened that we are doing this Dashakam 31, which is of Vamana Avataram on today, which happens to be our Onam day. So it is ample proof
that we are all blessed with the, that is Lord's blessings are with us. So I feel really nice. Thank you.